नमो नारायणाय नमः। आज आप दिव्य शक्तिशाली विष्णु सहस्रनाम स्तोत्र का श्रवण करने जा रहे हैं। जगत के पालनकर्ता भगवान विष्णु का यह स्तोत्र श्रवण करने से पितृदोष, ग्रह दोष, प्रेत बाधा और तंत्र दोष का निवारण होता है। पितृ शांत होते हैं, पितरों को मोक्ष की प्राप्ति होती है। इस स्तोत्र का पाठ करने से सभी प्रकार की नकारात्मक ऊर्जा का नाश होता है। श्री हरि भगवान विष्णु की कृपा प्राप्त होती है। चलिए अब सुनते हैं दिव्य विष्णु सहस्र नाम स्तोत्र। ओम विश्वं विष्णुर्वषट्कारो भूत भव्य भवत् प्रभुः भूतकृद्भूत भृद्भावो भूतात्मा भूत भावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोच्छरैव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शिवस्थाणु भूतादिर्निधिरव्ययः शम्भवो भावनो भरता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोमर प्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठः स्थरविरो ध्रुवः आग्रह शाश्वतः कृष्णो मोहिताक्षः प्रतर्दनः भूतस्त्रीकेतुबधाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः तज्ञः कृतिरात्मवान् सुरेशः शरणं शरम विश्वरेता प्रजा भवः अहः संवत्सरो व्यालः प्रत्ययः शर्वदर्शनः अजः शर्वेश्वरः सिद्धः सिद्धि सर्वादिरच्युतः भ्रशा कपिरमेयात्मा शर्वयोगविनिःश्रितः असुर वसुमनाः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रु विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतः स्थावरारोहो महातपा सर्वगः सर्वविदभानु विश्वक्सेनो जनार्दनः वेदो वेदविदेदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षासुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सरघुतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो साहु महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादुतिः अनिर्देश्य वपुः श्रीमान् नियात्मा महादृढः विश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभासुतपा पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अनूदुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषः स्रगवी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृतात्मा संवृतः सम्प्रमर्दनः अहः संवत्सरतको वह्नि रनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः शतकर्ता सत्कृतः साधु जह्नुन्नारायण नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुषिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः
सिपिविष्टास्प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः हृद्धा स्पष्टाक्षरो मन्त्र चन्द्रांशुरभास्करद्युतिः अमृतांशुद्भवो भानुसबिन्दुः सुरेश्वरः औषधम् जगतः सेतु सत्यधर्म पराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः महाकामकृत्कान्तः महाकामप्रदः प्रभुः युगादिकृतयुगावरतो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजिता इष्टो विशिष्टः शिष्टेष्टः शिखण्डीनहुसो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुरमहीधरः अच्युतः प्रतितः प्राणदो वासवानुजः अपां निधिरधिष्ठान अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुरि वरदो वायुवाहनः वासुदेवो बृहद्वादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः सौरिजनेश्वरः अनुकूलः सतावरतः पदमी पद्मनिभीक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भः शरीरभृत महर्ऋद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः सरभो भीमः शमयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमितासनः उद्भवः क्षोभरो देवः श्रीगर्भः परमेश्वरः कारणं करता करता गहनो गुहः व्यवसायो व्यवस्थान संस्थानः स्थानदो ध्रुवः परर्धि परमस्पष्टः स्तुष्टः पुष्टः सुभीक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रतु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणु प्रमाणं बीजमव्ययम् अरथो नरथो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्तविष्ठोर्भूर्धर्मयूपो महामखः नक्षत्रनेमि नक्षत्री चामः मही समीहनः यज्ञयुज्यो महेज्यश्च क्रतुः शत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा शरवज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सृहत मनोहरोजितक्रोधो वीरबाहुरविदारणः स्वापनः स्ववसो व्यापी नैकात्मा नैककर्म कृत वत्सरो वत्सलो वत्सी रत्नगर्भोधनेश्वरः धर्मगुद्धर्मकृद्धर्मी सत्क्षरमक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः भवस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देव भृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता पिण्डो भूरि दक्षिणः सोमपो व्रतपः सोमः गुरुजित पुरुषोत्तमः विनयो जयः सत्यसन्धो दासार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो अमित विक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकाजो महार्हः स्वाभाव्यो हितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तिकृत महाबराहो गोविन्दः सुषेणः कनकाङ्गदी योगभीरो गहनो गुप्तचक्रगदाधरः मेधास्वाङ्गोजिता कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिविस्पृक् सर्वद्रव्याशो वाचस्पतिरयो निजः ऋषामासामगः साम निरबाणम् भेषजम् भिसक सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुबलेशयः रोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृतात्मा सञ्चेत्ता चेम कृच्छिवः श्रीवत्सवच्छा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदा श्रीसः श्रीनिवासः
श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकात्रयात्रयः स्वच्छः स्वङ्गः सदानन्दो मन्दिरज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ते छिन्न संशयः उदीर्णः सर्वतच्चूरनीशः शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशूकः शोकनाशनः अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः अब्दुन्नो अमित विक्रमः कालनेमिनिः वीरः शौरिः सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिरदेश वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म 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 विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्माज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रम् स्तुतिः स्तोतारणप्रियः पूर्णापूरयिता पुण्यः पूर्णकीर्तिरनामयः मनोजवस्तीर्थकरो वसुदेवता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमुना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूता वासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो द्रप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः सताननः एकोनैकः सबहकः किं यत्तत्पदमनुत्तमम् लोकबन्धुरलोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो धृतासीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृका सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोदितिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहु चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेद विवेकपा समावरतो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहः शुभाङ्गो लोकशारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागवः उद्भवः सुन्दरः सुन्दरत्ननाभः सुलोचनः हरको वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाहृदो महागरतो महाभूतो महानिधिः कुन्दः कुन्दरः कुन्दः परजन्यः पावनो निलः अमृतासो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः व्यग्रोधोदुम्बरो स्वत्थश्चारूरान्धनिषूदनः सहस्रार्चिः सप्तजिह्व सप्तैधाः सप्तवाहनः अमूर्तिरनघोचिन्तो भयकृतभयनाशनः अणुर्बृहत्कृशः स्थूलो गुणनिर्भृन्निर्गुणो महान् अधृतः स्वधृतः स्वास्य रागवंशो वंशवर्धनः भारभृत्कथितो योगी योगी सः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियाहोर्यः प्रियकृतप्रीतिवर्धनः विहाय स गतिर्ज्योतिः रुचिरहुतभुग्विभुः रविर्विरोचनः सूर्यः शवितारविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विन्नाशदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिलव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः रौद्रः कुण्डली चक्री विक्राम्योर्जितशासनः शब्दातिगः सद्दसः शिशिरः सरवरीकलः अक्रूरः पेशलो दक्षो दक्षिणः चमिनाम्बरः विद्वत्तमो वीतभयः पूर्णश्रवणकीर्तनः उत्तारणो दुष्कृतिः पूर्णो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थिता अनन्तरूपो अनन्तस्त्रीर्जितमन्युर्भयापः चतुरस्त्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजनमादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः सः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः
प्राणोपापनः प्रमाणं प्राणनिलयः प्राणवभ्रत प्राणजीवनः तत्तं तत्त्वविदेकात्मा जन्म मृत्युर्जरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृति यज्ञकृति यज्ञि यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत यज्ञगुह्यमन्नमन्नादैव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नन्दनः स्रष्टा सह पापनाशनः शङ्खभृन्नन्दकी चक्री सार्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः ॐ सर्वप्रहरणायुधनो नम इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं यैदं शृणुयान्नित्यं यश्चापि परकीर्तयेत् शुभं प्राप्नुयात् किञ्चित् गोमूत्रेह च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्याच्छूद्रः सुखमाप्नुयात् परमार्थी प्राप्नुयात् धर्मार्थार्थी चार्थमाप्नुयात् कामानमाप्नुयात् कामयार्थी प्राप्नुयात् भक्तिमान् यः सदुत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमवाप्नोति यः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दते भवत्तरोगोदितुमान बलरूपगुणान्वितः रोगार्तो मुच्यते रोगा बद्धो मुच्येत बन्धना भयान्मुच्येत भीतस्तु मुच्येतापन्नयापदः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्य वासुदेव परायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानामशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्तिः सामन्वितः युज्येतात्मसुखशान्ति श्रीधृति स्मृतिर्कीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे यौः स चन्द्रार्कनक्षत्राखं दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विद्रितानि महात्मनः ससुरासुरगन्धर्वं स यक्षोरगराक्षसं जगद्वसे वर्तते दंष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्तं तेजो बलं धृतिः वासुदेवात्मकान्यायुः मित्रं चेत्रज्ञैव च सर्वागमनाचारः प्रथमं परिकल्प्यते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमः जङ्गमं चेदं जगन्नारायणोद्भवः योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दन एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीलोकान् व्यापभूतात्मा भुङ्क्ते विश्वभोगव्ययमं निस्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेत् य इच्छेत पुरुषः यः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययम् भजन्ति ये पुष्कराक्षते यान्ति पराभवम् तत्सदिति श्रीमहाभारते शतसाहस्रां संहितायां वैयासिक्या मानुशासनिके पर्वणि विष्णुधृष्टिरसंवादे श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रं सम्पूर्णम्। ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय।